हरिं नमो भगवते वासुदेवाय नमः। हरिं नमो भगवते राधाकृष्णाय नमः। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सर्वलोकैकनाथं। ॐ अस्य स्मरणमात्रेण जन्म संसारबन्धना विमुच्यते नमस्तस्मै विष्णवे विष्णवे नमः समस्तभूतानां आदिभूताय भूतये अनेकरूपरूपाय विष्णवे विष्णवे। वैशम्भवाच सत्त्वधर्मानुशेषेण पावनानि च सर्वश युधिष्ठिर शान्तनं पुनरेवाभ्यवस्यत। युधिष्ठिरोवाच किमेकं दैवतं लोके किम् अप्येनं परायणं स्तुवन्तकं कर्मचन्तो प्रपोयो मानवाशुभं को धर्म सर्वधर्माणां भवतो परमो तपो किं जपन्न ज्योते जह्नो जन्म संसार बन्धना। श्रीविष्णुवाच जगत्प्रभो देवदेव अनन्त पुरुषोत्तम सुवर्ण नाम सहस्रेण पुरुष सदतोत्थितो त्वमेव अर्चयो नित्यं भगत्या पुरुषमव्ययं ध्यायेस्तुवन्नमस्यं च जुजुमानस्त्वमेव च अनादे निधनं विष्णु सर्वलोको महेश्वर लोकाध्यक्षस्तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्य सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोको नातो महद्भूत सर्वभूतो भवो भवम् एषो मे सर्वधर्माणां धर्माधिको तमो मतो जो भक्त्या पुण्डरीकाख्यं स्तब्धै चन्नरो सुधा परो मङ्गजो महो तेजो परो मङ्गजो परायणं पवित्राणं पवित्रं जो मङ्गलानां च मङ्गलं दैवतं देवतं नाचो भूतानाजो वयोपिता यतो सर्वाणि भूतानि भवन्यादे जुगागमे तस्मिंश्च प्रलयं सन्ति पुनरेव जुगाक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयावह जानि नामानि गौणानि विख्यातानि महात्मनां ऋषेभे परिगीतानि तानि वक्ष्यामि भूतये। अङ्गविश्वर विष्णुर्वषट्कारं भूतभव्यो भवत्प्रभो भूतकृद्भूतबुद्भावो भूतात्मा भूतभावनं भूतात्मां परमात्मा च मुक्तानं परमागते अव्ययो पुरुषो साक्षी चतुर्ज्ञाक्षर एव च योगो योगो विधग्नेता प्रधान पुरुषेश्वर नारसिंहवपु श्रीमान् केशवो पुरुषोत्तम सर्व सर्व शिवस्थानो भूतार्धे निधिरव्यय। सम्भवो वाहनो भरता प्रभो प्रभुरेश्वर स्वयंभो शम्भुरादित्य पुष्कराख्यो महास्वन अनादे निधनो धाता विधाता धातुरुत्तमा अप्रमेया ऋषिकेश पद्मनाभो मनप्रभो विश्वकर्मा नमस्तुष्टा अविष्टस्थविरुध्रुव अग्राह्य शाश्वतो कृष्ण लोहिदाख्यो प्रकरदनः प्रबोधत्सेगोधाम पवित्रं मङ्गलं वरं ईशान प्राणो प्राण ज्येष्ठ श्रेष्ठ प्रजापते हिरण्यगर्भ भूगर्भ माधव मधुसूदन ईश्वर विक्रमे धाने मेधावे विक्रमक्रम अनत्तमधुराधर्षा कृतज्ञा कृरतमवान् सुरेश शरणं शर्मा विश्वरेता प्रजागो असंवत्सरो व्याळ प्रत्यय सर्वदर्शन अजो सर्वेश्वरो सिद्ध सिद्धि सर्वादुरच्युत वृषाकवे आत्मा सर्वयोगो विनिश्रुत वशो वशो मना सत्य सम्मत्मा सम्यक् समाम् अमाघ पुण्डरीकाख्य वृषकर्मा वृषाकृते रुद्रलभो शिरालभ्रो विश्वजनि सुजिश्रुवान् अमृतो शाश्वतस्थानो वरारो महातपान् सर्वगो सर्वविद्भानो विश्वस्केन जनार्दन वेदो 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 व्यङ्ग वेदङ्गो वेदवित्कवे लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृतो चतुरात्मा चतुर्बाहो चतुर्दंष्ट्र चतुर्भुज भाजष्णभोजनं भुक्त्वा सहिष्णु जगदादिजो अमघो विजयं जेता विश्वजनि पुनर्वसो उपेन्द्रिय मनोभ्रंश रमाघ शुचिरुज्जित अतीन्द्र संग्रह स्वर्ग द्रुतमान्यमो यम वेद वैद्य सदा योगी वीरहा माधवो मधो अतीन्द्रिय महामायो महोत्साहो महाबलो महाबुद्धे महावीर्य महाजगते महाद्रुते अनिदिश्य वपो श्रीमान् मे आत्मा महाधृतो महेश्वासो महे भरता श्रीनिवासो सदङ्गते अनिरुद्धो सुरानन्द।